सखी सखी इति सखी पुल्लिङ्गशब्दः शब्दस्य अस्ति। प्रथमा सखी एकवचनान्तम् प्रथमा एकवचनान्तम्। अत्र बहूनि सूत्राणि अस्माभिः दृष्टानि प्रथमा एकवचनसिद्धये। पुनः संज्ञासूत्राणि अपि दृष्टानि, विधिसूत्राणि अपि दृष्टानि। इदानीं वयं यदा प्रथमा द्विवचने चलामः, सखी औ, सखी पुनः औ इत्येवं यदा प्रथमा द्विवचनस्य प्रत्ययः आगच्छति तदानीं कस्य प्राप्तिः भवति? अत्र सामान्येन यत् अस्माभिः इदानीं यावत् या प्रक्रिया पठिता तदाधारेण कस्य प्राप्तिः अस्ति? अत्र तद् वदन्ति वा? प्रथमा विभक्तेः अस्ति, कस्य प्राप्तिः विद्यते? प्रथमयोः प्रथमयोः सवर्ण इत्यस्य, यतोहि अकः प्रथम द्वितीययोः अचिपरे इत्येवं प्रकारेण तस्य अर्थः अस्ति। अक प्रत्याहारे च इकारोऽपि आगच्छति, अतः पूर्वसवर्ण दीर्घस्य प्राप्तिः अस्ति, किन्तु तस्य बाधनाय एकं सूत्रम् अत्र आगच्छति, सख्युरसम्बुद्धौ इति। किं सूत्रमस्ति? सख्युरसम्बुद्धौ इति। सख्युरसम्बुद्धौ, सख्युरसम्बुद्धौ। सख्युः अस्ति पुनः असम्बुद्धौ अस्ति इत्येवं प्रकारेण सूत्रेऽस्मिन् पदद्वयं दृश्यते, सख्युः असम्बुद्धौ च। सख्युः पुनः असम्बुद्धौ, किन्तु अत्र सूत्रान्तरैः अतिरिक्तानि पदानि अपि आगच्छन्ति, यतोहि यत् पदद्वयं दृश्यते तेन अर्थस्य पूर्णता न भवति। सख्युः, सख्युः अस्ति पुनः असम्बुद्धौ इति वर्तते, असम्बुद्धौ। अत्र पुनः इतोत् सर्वनामस्थाने, इतः सर्वनामस्थाने इति पदं सम्बध्यते। अस्तु, किं पदं सम्बध्यते? सर्वनामस्थाने, सर्वनामस्थाने। सर्वनामस्थानं च एका संज्ञा अस्ति इति अस्माभिः ज्ञायते। सर्वनामस्थाने इति पदं च इतोत् सर्वनामस्थाने इति एकं सूत्रमस्ति, तस्मात् आगच्छति। किं सूत्रमस्ति? इतोत् सर्वनामस्थाने, सर्वनामस्थाने। एवं प्रकारेण एकं सूत्रमस्ति, इतः सर्वनामस्थाने इति पदं लभ्यते। पुनः गोतो णित् इति सूत्रात् णित् इति पदम् आगच्छति। किं पदम् आगच्छति? णित् इति पदम् आगच्छति। कुतः आगच्छति? गोतो णित् इति सूत्रात्। आम्, गोतो णित् इति सूत्रमस्ति, ततः णित् इति पदम् आगच्छति। पुनः एतस्य सूत्रस्य संख्यां पश्यामः। सख्युरसम्बुद्धौ इत्यस्य सप्तमाध्यायस्य प्रथमपादस्य 92तमं सूत्रमस्ति एतत्। अतः अत्रापि अङ्गस्य अधिकारः भवति। अतः अङ्गस्य इति आगच्छति, किन्तु एतत् षष्ठ्यन्तं भवति। अङ्गस्य इति अधिकारसूत्रं कीदृशं? षष्ठ्यन्तं विद्यते। अस्य च अत्र अर्थकरणाय पञ्चम्यन्तत्वेन विपरिणामः भवति। ध्वनिः श्रूयते वा? अहं न श्रोतुं शक्नोमि। न श्रूयते न दृश्यते च। न श्रूयते। नेट समस्या, प्रतीक्षामहे। आम्।
क्षन्तव्याः मीट् समस्या जाता आसीत् काचित्। आम्, श्रूयते इदानीं? आमां श्रूयते। यस्य यः अधिकारः अस्ति तत् यद्यपि षष्ठ्यन्तत्वेन अधिकारसूत्रस्य निर्देशः विद्यते, किन्तु अत्र अर्थकरणाय एतस्य पञ्चम्यन्तत्वेन विपरिणामः भवति, अतः अङ्गात् इति पदम् अत्र आगच्छति। अस्तु, पुनः सख्युः इति अपि पञ्चम्यन्तम् अस्ति, अङ्गात् इत्यपि पञ्चम्यन्तं विद्यते, अतः द्वयोः परस्परम् अन्वयः भवति। एतानि पदानि अस्माकं भवन्ति अर्थकरणाय। अत्र सूत्रत्रय अतिरिक्तं सम्बन्धः भवति। सूत्रद्वयं विधिसूत्रं पुनः एकम् अधिकारसूत्रम् अत्र सम्बध्यते एवम् अस्माभिः दृश्यते। पुनः सख्युः इत्यपि पञ्चम्यन्तं पदमस्ति, अङ्गात् इति एतदर्थं पञ्चम्यन्तत्वेन विपरिणामः अस्य क्रियते अन्वयाय। पुनः असम्बुद्धौ इति विद्यते, एतत् सप्तम्यन्तं पदं भवति, पुनः सर्वनामस्थाने इत्यपि सप्तम्यन्तं पदं भवति। अतः इदानीं वयं यदि पश्यामः तर्हि सखी सख्युः अङ्गात् इत्यनयोः अन्वये कृते सति अत्र अर्थः आगच्छति सखी शब्दः यस्य अङ्गसंज्ञा अस्ति, सखी शब्दः यस्य अङ्गसंज्ञा अस्ति तस्मात् सख्युः अङ्गात् इत्युक्ते अङ्गसंज्ञकात् सखी शब्दात् इत्येवमपि वक्तुं शक्नुमः। अङ्गसंज्ञकात् सखी शब्दात् यतोहि पञ्चम्यन्तम् अस्ति, अतः अङ्गसंज्ञकात् सखी शब्दात् परस्य इत्येवम् अर्थः आगच्छति खलु। अस्तु, तर्हि सख्युः इत्यनयोः यदा सम्बन्धः क्रियते तर्हि अङ्गसंज्ञकात्, यतोहि अङ्गसंज्ञा अस्ति खलु, अङ्गसंज्ञकात् कस्य अङ्गसंज्ञा भवति? सखी शब्दस्य। सखी शब्दस्य, किन्तु अङ्गसंज्ञा विधायकं सूत्रं किम्? यस्मात् प्रत्ययविधि तदा प्रत्ययविधिस्तदा प्रत्ययलिङ्गम्। अतः प्रत्ययस्य विधानं यस्मात् क्रियते तस्मिन् प्रत्यये परे प्रकृतिस्वरूपस्य अङ्गसंज्ञा भवति इति तस्य सामान्यार्थः अस्माभिः अवगन्तुं शक्यः। तर्हि अङ्गसंज्ञकात् सखी शब्दात् अङ्गात् सख्युः इत्यनयोः अन्वयेन अर्थः आगच्छति। पुनः कः अर्थः आगच्छति? असम्बुद्धौ सर्वनामस्थाने। असम्बुद्धौ सर्वनामस्थाने इति सप्तम्यन्तं पदमस्ति, अतः सम्बुद्धिवर्जं सर्वनामस्थानम् इत्येवं प्रकारेण अत्र अर्थः अस्माभिः दृश्यते वृत्तिक्रमे। सम्बुद्धिवर्जं कस्य अर्थः कृतः? असम्बुद्धौ इत्युक्ते सम्बुद्धिभिन्ने। सम्बुद्धिसंज्ञा संबोधनस्य एकवचनस्य भवति। संबोधनस्य एकवचने यः प्रत्ययः अस्ति तस्य संबुद्धिसंज्ञा इति अस्माभिः ज्ञायते। केन सूत्रेण संबुद्धिसंज्ञा अस्ति, शीघ्रं वदन्ति वा? एकवचनं सम्बुद्धिः। एकवचनं सम्बुद्धिः इत्यनेन संबोधनस्य एकवचनस्य संबुद्धिसंज्ञा भवति। अतः असम्बुद्धौ इति वदामः चेत् संबुद्धिभिन्ने, संबुद्धिभिन्ने पुनः सर्वनामस्थाने इत्यनयोः परस्परम् अन्वयः अस्ति। असम्बुद्धौ सर्वनामस्थाने, अतः संबुद्धिभिन्ने सर्वनामस्थाने परे इत्येवं प्रकारेण सामान्यार्थः अस्य अंशस्य यद्यपि आयाति, तथापि सख्युः अङ्गात् अनेन सह अन्वयाय सख्युः अङ्गात् परं यत् संबुद्धिभिन्नं सर्वनामस्थानं, यद्यपि सर्वनामस्थानस्य णिद्वद् इत्यपि कर्तुं शक्यः, सर्वनामस्थानस्य णिद्वद् इत्येवं भवेत्, किन्तु णिद्वद् भावः आदेशरूपः नास्ति, अपि तु अतिदेशरूपः अस्ति। णिद्वद् भावः यदा वयं वदामः णित्वत् भवति, अस्य कः अर्थः भवति? णित्वत् भवति, एतत् अस्ति खलु णित्,
अयं प्रथमान्तं पदमस्ति एतत्, अतः अस्य अर्थः भवति णित् वद् भवति। यतोहि एतत् किम् अस्ति, सख्युः असम्बुद्धौ। एतत् भवति अतिदेशशास्त्रं। कीदृशं शास्त्रं भवति? अतिदेशशास्त्रम्। अतिदेशशास्त्रम्। अतिदेशं शास्त्रम्। अतिदेशस्य अस्माभिः पूर्वमपि चर्चा कृता अस्ति खलु। अतिदेशस्य कः अभिप्रायः भवति? अतिदेशशास्त्रं भवति एतत्। कीदृशम्? एतत् विधिसूत्रं नास्ति, अपि तु अतिदेशसूत्रम् अस्ति। अतिदेशशब्दस्य अस्माभिः पारिभाषिकत्वं दृष्टमासीत् खलु। अतिदेशशब्दः पारिभाषिकः विद्यते अत्र शास्त्रे इति वयं जानीमः। अतिदेशशब्दस्य अर्थः स्मर्यते? अन्यतुल्यत्वस्य विधानम्। आम्, अन्यतुल्यत्वस्य विधानम्। एवं किमस्ति, इदानीं शास्त्रम् अस्ति, अतिदेशं करोति, अतः अतिदेशसूत्रं किं भवति? अन्यतुल्यत्वस्य विधानम्। अन्यतुल्यत्वस्य विधायकम् अतिदेशसूत्रत्वं। तर्हि अतिदेशः नाम किम्? अन्यतुल्यत्वम्। अन्यतुल्यत्वस्य यदा वयं विधानं कुर्मः, यदा वदामः अयम् एतादृशः अस्ति, वस्तुतः तादृशः नास्ति, किन्तु तस्मिन् कश्चन नूतनः गुणः आरोप्यते, तदानीम् एतद् उच्यते अतिदेशः। तर्हि अयम् एतत् सख्युः असम्बुद्धौ इति सूत्रं भवति अतिदेशसूत्रम्। अतः अत्र यत् प्रथमान्तं पदं विद्यते तत् आदेशविधायकं नास्ति, यतोहि विधिसूत्रेण आदेशः क्रियते, पुनः अतिदेशसूत्रेण अतिदेशः क्रियते। अतिदेशः क्रियते इत्युक्ते णित् इति यत् प्रथमान्तं पदं गोतोणित् इति सूत्रात् आगतम्। तस्य कः अर्थः भवति इदानीं? णिद्वद्। णिद्वद् इत्युक्ते णित् सदृशम्। णिद्वद् इति अयम् अस्य अर्थः भवति। कः अर्थः भवति? णित्वत्, णित् सदृशम्। सदृशम् इत्युक्ते णकारः इत्यस्य तत् सदृशम्। अस्यैव विधानम् अनेन सूत्रेण क्रियते। अन्यतुल्यत्वस्य विधानं कस्मिन् क्रियते? पुनः पश्यन्तु, असम्बुद्धौ सर्वनामस्थाने इति पदम् अस्ति। सम्बुद्धिभिन्ने सर्वनामस्थाने परे अंगसंज्ञकात् सखिशब्दात् इत्येवम् अर्थः आगतः। किन्तु इदानीं णिद्वद् भावः अस्यैव क्रियते। सम्बुद्धि भिन्न सर्वनामस्थान प्रत्ययः यः अस्ति तस्यैव णिद्वद् भावः क्रियते। अतः अर्थकरणाय अन्वय प्रदर्शनाय स्पष्टतया अस्य प्रथमान्तत्वेन प्रयोगः कृतः। यत् सम्बुद्धि भिन्नं सर्वनामस्थानं णिद्वद् भवति। सम्बुद्धि भिन्नं सर्वनामस्थानं णिद्वद् भवति। यद्यपि असम्बुद्धौ सर्वनामस्थाने इति सप्तम्यन्तम् अस्ति, तथापि अतिदेशेन सह अत्र अन्वयाय अत्र प्रथमान्त प्रयोगः अस्य भवति। एवं प्रकारेण सूत्रस्य अर्थः भवति अंगसंज्ञकात् सखिशब्दात् यः यत् सम्बुद्धि भिन्नं सर्वनामस्थानं तत् णिद्वद् भवति इति। अस्तु, स्पष्टमस्ति किञ्चित्? एकवारं अत्र पदानि स्पष्टानि खलु। सख्युः असम्बुद्धौ सर्वनामस्थाने अंगात् पुनः णित् इति। एतत् अतिदेशशास्त्रं भवति। अतः णित् इत्यस्य कः अर्थः अत्र क्रियते? णित्वत् इति, णित् सदृशं। यतोहि प्रथमान्तं पदम् अस्ति, प्रथमान्तं पदम् आदेशविधायकं भवति इति वयं जानीमः, किन्तु एतत् अतिदेशशास्त्रम् अस्ति खलु। अतः अतिदेशः क्रियते, अन्यतुल्यत्वस्य विधानं क्रियते अत्र। पुनः केन तुल्यं भवतु इति विधीयते, तद् बोधयितुं णित् इति पदम् अस्ति। अतः णिद्वद् भवति इति तस्य अर्थः स्वीक्रियते। एतावत् स्पष्टमस्ति?
आम् आम् अयं आम् अस्तु पुनः महोदय पश्यतु यथा उक्तवती आसीत् तस्मिन् समये तथैव एकवारं पुनः सूत्रार्थः। सूत्रार्थः भवति अङ्गसंज्ञकात् सखिशब्दात् परम् सम्बुद्धिभिन्नं सर्वनामस्थानं णिद्वद् भवति इति। एतस्य वयम् अर्थं पश्यामः, यदि वृत्तौ पश्यामः तर्हि सख्युः असम्बुद्धौ इति सूत्रानन्तरं लघुसिद्धान्तकौमुद्यामपि एवम् एव वृत्तिः लिखिता अस्ति। सख्युः अङ्गात् इत्युक्ते अङ्गसंज्ञकात् सखिशब्दात्। सख्युः अङ्गात् एतत् पदद्वयं सहैव स्थापितम्। एतस्य कृते वयम् एवं वक्तुं शक्नुमः खलु, अङ्गसंज्ञकात् सखिशब्दात्, यतोहि पञ्चम्यन्तम् अस्ति, अतः एवम् अर्थः लिखितः। वस्तुतः अत्र सख्युः अङ्गात् इति पदद्वयं तद्वदेव स्थापितम् अस्ति। अस्तु, पुनः सख्युः अङ्गात् परम्, परस्य इति यत् परिभाषया लभ्यते तत् परम् इत्यनेन विपरिणामः कृतः विद्यते। यतोहि परम् अत्र अतिदेशः करणीयः, अतः एतस्मात् परं यत् सम्बुद्धिभिन्नं, पुनः पश्यन्तु, सख्युः अङ्गात् परं पुनः लिखितं सखिवर्जं। वर्ज शब्दस्य अर्थः अस्माभिः ज्ञायते। वर्ज शब्दस्य अर्थः ज्ञायते विहाय सखिवर्जम् इत्युक्ते सखि शब्दं विहाय अथवा सखि शब्दातिरिक्तः यः शब्दः। सख्युः सम्बुद्धिवर्जं क्षन्तव्य, सखिवर्जं नास्ति, सम्बुद्धिवर्जम् अस्ति, असम्बुद्धौ अस्ति सम्बुद्धिवर्जं। सख्युः अङ्गात् परं सम्बुद्धिवर्जम् इत्युक्ते सख्युः अङ्गसंज्ञकात् सखिशब्दात् परे सम्बुद्धिभिन्नं किमस्ति, सर्वनामस्थानं। यतोहि सर्वनामस्थाने इति पदेन सह असम्बुद्धौ इत्यस्य अन्वयः, अतः सम्बुद्धिवर्जम्। अस्य कः अर्थः कृतः, सम्बुद्धिवर्जम्, सम्बुद्धिवर्जम्। पुनः सर्वनामस्थानम्, अस्य तु अस्त्येव, अतः संवर्जं किं भवेत्, सर्वनामस्थानम्। पुनः एतत् कीदृशं भवति, णित्वद् भवति, णिद्वद् भवति। इदानीं केवलम् अत्र अतिदेशः क्रियते। अस्तु, पुनः अस्य विधिशास्त्रे अग्रे प्रयोगः अस्माभिः द्रक्ष्यते। अस्तु, एतावत् स्पष्टमस्ति। आम् महोदय अस्तु, अतिदेशः किम् अस्ति, एकवारं यदि आं वदन्तु। पुनः वदति, अतिदेशः किम् अस्ति। आम्, आदेशः किं भवति पश्यन्तु, यथा आदेशः अत्र क्रियते, एवं चिन्तयन्तु, इकारस्य स्थाने अनङ्ग आदेशः कृतः आसीत् अस्माभिः प्रथमा एकवचने। तर्हि किं भवति, अयम् इकारः पुनः निवर्तते, अत्र अनङ्ग आगच्छति, एवं भवति खलु, अनङ्ग आगच्छति, सम्यक्। किन्तु यदा अतिदेशः क्रियते तदानीम् एतादृशं किमपि परिवर्तनं न दृश्यते, अपि तु केवलं बुद्धिविपरिणामः भवति। यथा इदानीं परिस्थितिं पश्यामः एतस्य, एतत् पदानि स्पष्टानि खलु, अर्थः स्पष्टः, अन्वयः स्पष्टः, अग्रे चलामः, स्पष्टं भविष्यति। पश्यन्तु, अत्र किमस्ति, अङ्गसंज्ञायै परे कश्चन प्रत्ययविधानम् अपेक्षितं भवति खलु, यतोहि प्रत्ययविधिः, यस्मात् प्रत्ययविधिः तदादिप्रत्ययेङ्गम् इत्येवम् उच्यते खलु, अतः अङ्गसंज्ञायै प्रत्ययविधिः अपेक्षिता इति वक्तुं शक्नुमः, वक्तुं शक्नुमः खलु। अतः सखिशब्दात् यदा प्रत्ययविधिः क्रियते तत्रापि प्रथमायाः एकवचने अस्माभिः रूपनिष्पत्तिः दृष्टा, अतः प्रथमा द्विवचनस्य प्रसङ्गवशात् प्रत्ययः स्वीक्रियते। एवम् अङ्गसंज्ञा तु सर्वत्र भवत्येव। तर्हि औ प्रत्ययः यदा अस्ति, इदानीं पश्यन्तु, अयं प्रत्ययः सम्बुद्धिभिन्नः अस्ति खलु, एतस्य बुद्धिसंज्ञा अस्ति वा,
नास्ति। सम्बुद्धिसंज्ञा अस्ति औ इत्यस्य नास्ति। नास्ति। सर्वनामसंज्ञा अस्ति। सर्वनामस्थानसंज्ञा अस्ति। सर्वनामस्थानसंज्ञा अस्ति। आम् सम्बुद्धिभिन्नम् अस्ति पुनः सर्वनामस्थानसंज्ञकम् अस्ति। सर्वनामस्थानसंज्ञा केन सुडनपुंसकः। दन्नपुंसकस्य सुडनपुंसकस्य सुट् सु औ जस् अम् औट् एते पञ्च प्रत्ययाः सर्वनामस्थानसंज्ञकाः इति वयम् अतः औ सु औ जस् अम् औट् एतेषु प्रत्ययेषु प्रथमा द्विवचनस्य औ प्रत्ययोऽपि अस्ति। अतः अस्य सर्वनामस्थानसंज्ञा अस्ति पुनः सम्बुद्धिभिन्नोऽपि अस्ति अयम्, यतोहि अस्य सम्बुद्धिसंज्ञा नास्ति। तर्हि अत्र किं भवति? सम्बुद्धिभिन्नं सर्वनामस्थानम् अंगसंज्ञकात् सखिशब्दात् परं यद् भवेत्। तर्हि अत्र सखिशब्दस्य का संज्ञा अस्ति? अंगसंज्ञा। अंगसंज्ञा अस्ति खलु। अतः अंगसंज्ञकः सखिशब्दः अस्ति। अस्तु, पुनः तस्मात् परम् औ अस्ति। औ इत्युक्ते सम्बुद्धिभिन्नं सर्वनामस्थान प्रत्ययः विद्यते। अतः अयं प्रत्ययः इदानीं णिद्वत् भवति। यद्यपि अत्र नकारः अस्ति वा? औ इत्यत्र नकारः न दृश्यते। नास्ति। नास्ति। णकारस्य इतसंज्ञा अपि नास्ति। अतः णित् नास्ति, किन्तु णित् वद् भवतु इति अतिदेशः क्रियते। एवम् अतिदेशः क्रियते। वस्तुतः यत् णित् नास्ति तदपि णित् सदृशः व्यवह्रियेत इत्येवं निर्देशः सख्युरसम्बुद्धौ इति सूत्रेण क्रियते। अतः वयं दृष्टवन्तः एतत् किम् अस्ति? सखी शब्द विषयकम् एव अस्ति, अन्य शब्द विषये एतत् सूत्रं न प्रवर्तते। अतः किम् अस्ति? एतस्य परिस्थितिं यदा वयं पश्यामः, पश्यन्तु, एतत् स्पष्टमस्ति किञ्चित्? पश्यन्तु, अत्र के प्रत्ययाः भवितुम् अर्हन्ति? सखी शब्दानन्तरम् अंगसंज्ञक सखी शब्दानन्तरं सु औ जस् पुनः अम् औट् एतेषु कश्चनापि प्रत्ययः भवितुम् अर्हति। पुनः अयं सु कीदृशः भवेत्? सम्बुद्धिभिन्नः भवेत्, अस्य सम्बुद्धिसंज्ञा न भवेत्। अस्य सम्बुद्धिसंज्ञा न भवेत्। तर्हि एते प्रत्ययाः णिद्वद् भविष्यन्ति। इत्युक्ते सुप्रत्ययेपि णकारस्य इतसंज्ञा नास्ति, औ इत्यत्र कुत्रापि णकारस्य इतसंज्ञा वस्तुतः नास्ति खलु। अतः वस्तुतः एते प्रत्ययाः णित् न सन्ति, किन्तु णिद्वद् भवतु, णित् सदृशः एते प्रत्ययाः णित् सदृशाः इत्येवम् उच्यते। अयम् एव उच्यते णिद्वद् इति। स्पष्टमस्ति? तर्हि सखी शब्दानन्तरं पुनः सखी शब्दोऽपि कीदृशः? यस्य अंगसंज्ञा अस्ति। इत्युक्ते अस्मात् एव एते प्रत्ययाः यदा विधीयन्ते तदानीम् एतेषां प्रत्ययानां णिद्वत्वं भवति। यद्यपि एते णित् प्रत्ययाः न सन्ति तथापि णित्वत् इत्युक्ते णित् प्रत्यये एकेपि व्यवहाराः ते व्यवहाराः अत्रापि भविष्यन्ति। अस्तु, णित् प्रत्यये परे यः व्यवहारः शास्त्रे उच्यते तत् सुप्रत्यये परे अपि भविष्यति, औ प्रत्यये परे अपि भविष्यति। यतोहि सखी शब्दानन्तरं तेषां विधानं यदा भवति तदानीं सखी शब्दस्य अंगसंज्ञा, पुनः अंगसंज्ञकात् सखी शब्दात् परं यः सर्वनामस्थान प्रत्ययः भवति
यत् सर्वनामस्थानं भवति तस्य णिद्वत्वं विधीयते। केन सूत्रेण विधीयते? सख्युरसम्बुद्धौ। केन सख्युरसम्बुद्धौ। सख्युरसम्बुद्धौ। एतत् वयं स्मरामः। सख्युरसम्बुद्धौ। इदयोगस्थलम् आगच्छति। एतत् स्पष्टमस्ति इदानीम्। अनेन अतिदेशमात्रं क्रियते, काचित् विधिः न जाता इदानीम्। आदेशे आदेशः न जातः कश्चन। आं एकः प्रश्नः अस्ति। वदन्तु गायत्री जी। यथा नास्ति कृपया। तथा वयं कथं कुर्मः? ऋत् नास्ति तथापि वयं ऋत् कुर्मः, अपि तु एतादृशव्यवहारः सामान्यलौकिकव्यवहारे न दृश्यते। यथा नास्ति आं पश्यन्तु, यथा अस्माभिः साहित्ये एकः प्रयोगः क्रियते खलु, चन्द्र इव मुखम्, चन्द्रमुखी इति नाम श्रुतवन्तः खलु। तर्हि तस्य मुखं चन्द्र अस्ति वा? चन्द्रः तु नास्ति मुखं, नास्ति खलु। किन्तु तस्य तुलना क्रियते, अस्माभिः सौन्दर्यादिकं दृष्ट्वा तुलना क्रियते। तथैव सिंहो माणवकः, बालकः सिंहः अस्ति। पुनः इत्युक्ते एकः गौरबाहिकः इत्येवं प्रकारेणापि प्रयोगः अस्ति। इत्युक्ते बुद्धिः यस्य नास्ति तस्य कृते प्रयोगः अस्ति। तर्हि एते सर्वेपि प्रयोगाः किं सन्ति? तुलनावशात् क्रियन्ते। इत्युक्ते सादृश्यवशात् क्रियन्ते। यद्यपि बालके सिंहत्वं नास्ति, मुखे चन्द्रत्वं नास्ति, तथापि सादृश्यवशात् तत्र अतिदेशः क्रियते। सादृश्यातिदेशः अतिदेशः क्रियते। यत् अयं माणवकः सिंहः अस्ति, एतत् मुखं चन्द्रम् अस्ति। यदा वयं चन्द्र इव मुखं यस्य इति वदामः तदानीं तु संशयः नास्ति, तदानीं सादृश्यम् उच्यते। किन्तु चन्द्रम् एव मुखं चन्द्रः एव इत्येवं प्रकारेण यदा व्यवहारः क्रियते, माणवकः सिंहः इत्येवं प्रकारेण यदा व्यवहारः क्रियते, तर्हि अतिदेशः भवति। तादृशः कश्चन गुणः तत्र अवलोक्यते। तेन आधारेण वयम् अतिदेशं कुर्मः। सः सिंहः नास्ति वस्तुतः, किन्तु सिंहः उच्यते। माणवकः सिंहः भवितुं न अर्हति, तथापि सिंहः उच्यते खलु, यतोहि तस्मिन् शौर्यादिकं तादृशाः दृश्यन्ते। तथैव अत्रापि किम् अस्ति? वस्तुतः णित् प्रत्ययः नास्ति, तथापि णित्वत् अस्ति। इत्युक्ते णित् प्रत्ययः णकारस्य इत् संज्ञा यस्मि तद्वत् अयम् अपि भवति। एतत् बुद्धिविपरिणामः केवलं क्रियते। सादृश्यातिदेशः तु कर्तुं शक्यते। एतत् णित् अस्ति एवं नोच्यते, किन्तु किम् उच्यते? णिद्वद् भवतु इति। वस्तुतः णित् नास्ति, णकारस्य इत् संज्ञा नास्ति एव स्पष्टम्, किन्तु णकारस्य इति संज्ञा यत्र अस्ति तादृशः यः णित् प्रत्ययः तद्वत् अयमपि अस्ति इत्येवम् अत्र शास्त्रं वदति। अतः वस्तुतः नास्ति, तथापि प्रक्रियाक्रमे अस्माभिः एतत् धरणीयम्। यतोहि शास्त्रं किम् अस्ति? असत्यं ज्ञापयित्वा पुनः सत्यं वदति। इत्युक्ते वस्तुस्थितिः या नास्ति, प्रकृतिप्रत्ययः वस्तुतः किम् अस्ति? सिद्धान्तरूपेण वाक्यम् एव स्फोटात्मकं, वाक्येनैव अस्माकं बोधः भवति। किन्तु वाक्यबोधाय अस्माकं प्रकृतिप्रत्ययविभागशिक्षणं शब्दशिक्षणं च शास्त्रं करोति। अतः शब्दशिक्षणाय अपि अत्र कल्पना कार्यते, बहुविधकल्पना क्रियते। अस्तु, एका कल्पना अत्र एषा अपि अस्ति। अस्तु, सम्यक् अस्ति। महोदय एकवारं वदतु, असत्यं किं किं वाक्यं असत्ये एका पङ्क्ति अस्ति। एका पङ्क्ति अस्ति, असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इति पङ्क्तिः अस्ति। इत्युक्ते श्लोकस्य द्वितीयं चरणम् अस्ति, असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते। एवम् अस्ति, पश्यन्तु। असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते, एषा पङ्क्तिः अस्ति।
समीहते। अर्थात महोदय असक्ति वर्तमनि। आम् तकार हलन्त अस्ति खलु वर्तमनि। आम् आम् वर्तमनि एतत्। आम्, इदानीं सम्यक् अस्ति। वर्तमनि, वर्तमा इत्युक्ते मार्गः, वर्तमनि इत्युक्ते मार्गे, असत्ये मार्गे स्थित्वा वयं सत्यस्य अन्वेषणं कुर्मः कार्येण अस्ति। अतः अत्र बहुविधकल्पना क्रियते शास्त्रे। अस्माभिः पूर्व पठितम् आम् अतिदेशसूत्रं यदस्ति वा स्थानी वदादेशो नल्विदौ इति अतिदेशसूत्रमस्ति वा? आम् स्थानिवत् क्रियते खलु, तत्र वयम् अतिदेशस्य चर्चां कृतवन्तः। आदेशः स्थानिसदृशः इत्युक्ते स्थानी न भवति, तथापि स्थानिसदृशः भवतु इत्येवं प्रकारेण तत्रापि अतिदेशः अस्ति। अतः एते प्रत्ययाः णित् न सन्ति, तथापि णिद्वद् भवतु इत्येवं प्रकारेण अतिदेशः क्रियते। इदानीं स्पष्टमस्ति? आम् आम् सम्यक्तया। आम्, तर्हि अत्र पश्यन्तु। इदानीं सखी औ इति यदा अस्ति, औ इत्यस्य णिद्वत्वं विधीयते केन सूत्रेण? सख्युरसम्बुद्धौ। क्षुरसम्बुद्धौ। इति सूत्रेण। अस्तु, पुनः यदा णित् प्रत्ययः परे भवति तदानीं किं कार्यं भवति इति वयं पश्यामः। अस्य णिद्वत्वं जातं। सखी पुनः औ यदा अस्ति तदानीम् औ यद्यपि णित् प्रत्ययः नास्ति तथापि णिद्वत्वं जातम्। इत्युक्ते अयं णिद्वद् भवति। णिद्वद् भवति इत्युक्ते अयमपि णित् अस्ति इति बुध्यते। णित् सदृशः भवति इत्युक्ते णित् भवति। पुनः अत्र एकं सूत्रम् आगच्छति, अचोणिति इति। किं सूत्रमस्ति? अत्र णिद्वत्वविधानेन किं कार्यं करणीयं तद् वदति। अचोणिति, अचोणिति, णिति। इत्येवं प्रकारेण अस्ति। अत्र अचः अस्ति, पुनः णिति अस्ति। अचः अस्ति पुनः णिति। पुनः अत्र यत् णिति इति पदं भवति, अचः अस्ति, अचः इत्यत्र षष्ठी विभक्तिः अस्ति। अचः इत्युक्ते अच् प्रत्याहारस्थ वर्णानाम् इत्येवं प्रकारेण अस्य अर्थः अस्माभिः ज्ञेयः। अच् इत्यस्य षष्ठ्यन्तम् अस्ति, पुनः णिति इत्येवम् अस्ति पदम् णिति। अत्र अंशद्वयं भवति। णिति इति सप्तम्यन्तं पदमस्ति, पुनः अत्र ञित् पुनः णित् इत्येवम् अंशद्वयं भवति। कः अंशः भवति? इति णिति। ञित् भवति, पुनः णित् भवति। कथं भवति? एतत् समस्तं पदमस्ति णिति इति। ञ च ण च इति ञणौ इत्येवं प्रकारेण अन्वयः अत्र भवति। ञ च ण च इति ञणौ। पुनः तौ इतौ यस्य इत्युक्ते ञणौ इतौ यस्य इत्येवं प्रकारेण विग्रहः क्रियते। ञणौ इतौ यस्य, यस्य तौ। पश्यन्तु, यणौ अस्ति, तौ इतौ ययोः, ययोः इत्येवं कुर्मः यतोहि द्विवचनम् अस्ति। ययोः तौ ङितौ, णितौ इत्येवं प्रकारेण अस्य अन्वयः दृश्यते। पुनः तयो तस्मिन् परे इत्येवं प्रकारेण अत्र एकवचने प्रयोगः कृतः विद्यते। एवं ञ च ण च इति यणौ
तौ इतौ यस्य इत्येवं प्रकारेण अत्र एकवचने प्रयोगः दर्शितः। एवम् अवगमाय वयम् अत्र पश्यामः पूर्वं ञ च ण च इति यणौ तौ इतौ इत्युक्ते यकारः इति यस्य तत् किम् उच्यते ञित्। पुनः णकारः इति यस्य तद् उच्यते णित्। अस्तु, पुनः ञ च ण च यणौ तौ इतौ यस्य इत्येवं प्रकार एकवचने अत्र प्रयोगः दर्शितः। यतोहि णिति अस्ति, णिति इति प्रथमान्तं विद्यते, अतः समाहारः अत्र कृतः विद्यते। समाहारद्वन्द्वः विद्यते अत्र। पूर्वम् इतरेतर कृतः, पुनः बहुव्रीहिसमासः कृतः विद्यते। यणौ इतौ यस्य इत्येवं प्रकारेण बहुव्रीहिसमासः विद्यते। द्विवचने प्रयोगः नास्ति, अपि तु यस्य। तत् किं भवति णित् इति। तत् किं भवति णित् भवति खलु, इत्येवं कर्तुं शक्नुमः णित्। एतन्नास्ति। अस्तु, अत्र किं भवति य च ण च इति यणौ तौ इतौ इत्युक्ते यणौ इतौ यस्य। अत्र पूर्वं द्वन्द्वसमासः कृतः, तत्रापि इतरेतर योग द्वन्द्वसमासः कृतः। पुनः यतोहि यणौ इति द्विवचने प्रयोगः अस्ति, पुनः यणौ इतौ यस्य अत्र बहुव्रीहिसमासः अस्ति। अस्तु, यणौ इतौ यस्य तत् किं भवति णित् इत्येवं प्रकारेण उच्यते। तस्मिन् णिति, तस्मिन्, अर्थात् यत् यकारः इति यस्य तस्मिन्, पुनः णकारः इति यस्य तस्मिन् परे इत्येवम् अर्थः आगच्छति खलु। यतोहि सप्तम्यन्तम् अस्ति, अतः कया परिभाषया अयम् अर्थः लभ्यते? तस्मिन् इत्युत्तरस्य तस्मिन् इत्युत्तरस्य तस्मिन् इति निर्दिष्टपूर्वस्य तस्मिन् इति निर्दिष्टे पूर्वस्य। अस्तु, तर्हि अत्र ञिति इति पदे अस्माभिः दृश्यते द्वन्द्वगर्भक बहुव्रीहिः उच्यते। अयं किम् उच्यते? यतोहि अत्र द्वन्द्वसमासः, पश्यन्तु अत्र द्वन्द्वसमासः अस्ति खलु। पुनः अग्रे कः समासः विद्यते? बहुव्रीहिः। बहुव्रीहिः अस्ति खलु। पुनः ञिति इति पदे वयं यदि समासविचारं कुर्मः तर्हि अत्र द्वन्द्वः दृश्यते। पुनः महोदय, ध्वनिः न श्रूयते। न श्रूयते महोदय। नेट्वर्क् समस्या वर्तते। आम् सत्यम्। पूर्वकार्ये बहु अधिकं बाधा उत्पन्ना जाता। कदाचित् अहं चिन्तयामि यत् ह्यः देहल्यां वृष्टिः अभवत्, एतेन कारणेन तत्र नेट् समस्या जाता। आम्, सत्यम्। भवितुमर्हति। कोऽपि एतावत् नियमः नास्ति कि नेट्वर्क् समस्या कदापि न भवति, केवलं अध्ययनं भवति। तमिळ्नाडु न भवति कदापि नेट् समस्या, अत्र वृष्टिरेव नास्ति। तर्हि सर्वे तमिळ्नाडु आगमिष्यामि। नेट्वर्क् समस्या न भवति महोदय।
केवलं वृष्टिकारणेन न भवति चेत् समस्या तत्रापि भवति। बहु न्यूनं भवति अत्र कदाचित्। भ्राता सर्वे वयं सर्वे तमिळ्नाडुम् आगमिष्यामि। गदाधर महोदय, तो स्वागतमस्ति सन्यासिनी। वदन्तु। नमो नमो नमः। नमः। रेकार्ड् मध्ये अपि एवमेव भविष्यति? रेकार्ड् अस्ति वा? आं सत्यं सत्यं रेकार्डिङ्ग् चलति। तत्र एव एवमेव भविष्यति। मूले भवति तर्हि अग्रे अपि भवति। ङिच्च इत्युक्ते किम्? हरि ओम्। आं श्रूयते, वदन्तु। एतत् वारं वारं समस्या जायमाना अस्ति। आम्। तर्हि अस्माभिः किं दृष्टम्? अत्र बहुव्रीहि समासः अस्ति, द्वन्द्वगर्भक बहुव्रीहि समासः अस्ति। फलकं दृश्यते खलु? तर्हि अत्र एवं प्रकारेण समासः अस्ति। यति इणिति प्रत्यये परे। यत् इणित् कश्चन प्रत्ययः भवति, अतः यति इणिति प्रत्यये परे इत्येवं प्रकारेण अस्य पदस्य कश्चन अर्थः भविष्यति। अस्तु, एतत् स्पष्टमस्ति इणिति इति। अग्रे चलामः इदानीम्। एतत् स्पष्टमस्ति खलु? अस्तु, तर्हि अत्र अतिरिक्तं पदम् इतोपि आगच्छति, पश्यामः। अत्रापि अचोणिति इत्यस्य संख्यां पश्यामः चेत् सप्तमाध्यायस्य द्वितीयपादस्य एतत् भवति 15अधिकैकशततमं सूत्रम्। अत्रापि अङ्गस्य अधिकारः अस्ति खलु? अङ्गस्य अधिकारः अत्रापि भवति, यतोहि षष्ठाध्यायस्य चतुर्थपादात् आरभ्य एतत् सप्तमाध्यायस्य चतुर्थपर्यन्तम् एतत् गच्छति अङ्गस्य। अतः अङ्गस्य इत्यस्य अधिकारः अत्रापि अस्ति। तर्हि अचः अङ्गस्य इणिति, पुनः अत्र एकं पदम् इतोपि सम्बध्यते, वृद्धिः इति पदम्। वृद्धिः इति पदम् अत्र मृजेर् वृद्धिः इति सूत्रम् अस्ति। किञ्चिदिव पूर्वम् इतः ततः वृद्धिः इति पदम् आयाति। किं पदम् आयाति? वृद्धिः। कुतः? मृजेर् वृद्धिः इति सूत्रात्। मृजेर् वृद्धिः इति सूत्रात् वृद्धिः इति पदम् आगच्छति। वृद्धिः इति पदं च प्रथमान्तं विद्यते।
एतत् प्रथमान्तं पदम् अस्ति, पुनः अङ्गस्य इति षष्ठ्यन्तम् अस्ति, तथैव अचः इति षष्ठ्यन्तं, णिति इति सप्तम्यन्तं च विद्यते। अतः इति णिति प्रत्यये परे, अस्तु, इति णित् प्रत्यय बोधक, एतत् णिति इति पदं प्रत्यय बोधकं पदमस्ति। अतः इति णिति च परे एवं प्रत्यये परे अत्र न लिखितम्, इति णिति च परे इत्येव केवलं लिखितं, तथापि प्रत्यय संदर्भे अस्माभिः द्रक्ष्यते। यतोहि परं किं भवति, प्रत्ययः भवति, प्रत्ययः परश्च इति सूत्रबलेन परे कस्य विधानमस्ति, प्रत्ययस्यैव। अतः इयत् णित् प्रत्ययौ गृह्यते। तर्हि अचः, इति णिति प्रत्यये परे अचः पुनः अङ्गस्य अस्ति, अनयोः अन्वयः भवति। अस्तु, अचः अङ्गस्य अन्वयः भवति, अचः इति विशेषणं भवति, अनयोः द्वयोः अन्वयः, एतत् विशेषणं भवति, पुनः एतत् विशेष्यं भवति। अतः अचः अङ्गस्य इत्यस्य कः अर्थः भविष्यति, अजन्तस्य अङ्गस्य। तर्हि अंशद्वयोः अर्थः भवति अजन्तस्य अङ्गस्य, अजन्तस्य अङ्गस्य, अङ्गस्य। यतोहि विशेषणं तदन्तस्य बोधकः भवति इति वयं जानीमः। तर्हि अजन्तस्य अङ्गस्य इति णिति परे वृद्धिः भवति, अजन्तस्य अङ्गस्य इति णिति परे वृद्धिः भवति इत्येवं प्रकारेण अस्य अर्थः आगच्छति। अतः पुनः किमस्ति, सम्पूर्णस्य अजन्तस्य अङ्गस्य स्थाने वृद्धिः प्राप्यते, किन्तु अलोन्त्यस्य इति परिभाषया अन्त्यस्य अलः स्थाने एव भवति। अस्तु, पदानि स्पष्टानि सन्ति? आम्। एतस्य महोदय, आं वदन्तु। यदा वयं समासं कुर्मः ण्यो इतो यस्य तत् णित् इति वदामः, तर्हि एवम् अर्थः नागमिष्यति वा, यस्य णित् इति उभयं भवति यस्य एकस्य, तथा अर्थः नागच्छति वा? नहीं, पृथक् पृथक् अन्वयः भवति। इत्युक्ते द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति न्यायः अस्ति। अतः यणौ इतौ यस्य, अत्र यत् पदेन पुनः समासः क्रियते खलु, द्वन्द्वः कः अस्ति, यणौ इति, यणौ यण इति अंशद्वयम् अस्ति। तत्रापि य च ण च इति अंशः अस्माभिः दृष्टः खलु, ञकारः अंशः णकारः अंशः, तर्हि द्वन्द्वस्य अंशद्वयम् अस्ति। तर्हि द्वन्द्वान्ते श्रूयमाणं पदम् इत्येवं प्रकारेण न्यायः अस्ति। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते। अतः द्वन्द्वसमासस्य अन्ते यत् इत् पदं श्रूयमाणम् अस्ति तस्य प्रत्येकम् अन्वयः भवति। यकारेण सह अपि अन्वयः, अणकारेण सह अपि अन्वयः भवति। अस्तु, अतः पृथक् गृह्यते यत् णित् इति। अस्तु, तर्हि एतस्य परिस्थितिं पश्यामः। इदानीं किं भवति, अत्र अङ्गम् अपेक्षितं, सर्वादौ किम् अपेक्षितम्, अङ्गम् अपेक्षितम्, अङ्गसंज्ञकम्, अङ्गसंज्ञकः कश्चन भवतु अत्र। पुनः अत्र अन्ते किं भवेत्, अच् प्रत्याहारस्थः कश्चन वर्णः अत्र भवेत् अन्ते। अयम् अच् प्रत्याहारबोधकः, अच् प्रत्याहारस्थः कश्चन वर्णः अत्र गृह्यते। स्पष्टमस्ति? पुनः किं भवेत्, ङिति णिति इति उक्तम्। अतः ङित् भवेत् अथवा णित् भवेत्। अनन्तरं तर्हि किं भवति, अजन्तस्य अङ्गस्य वृद्धिः इत्येवम् उक्तं खलु, अजन्तस्य अङ्गस्य वृद्धिः, किन्तु अलोन्त्य परिभाषया अस्य अचः स्थाने वृद्धिः भवति। अस्तु, वृद्धिः आदेशः भवति, आदेशः स्पष्टमस्ति? अयं प्रत्याहारः वर्णः केवलं बोधाय लिखितः। अस्तु, अचः स्थाने वृद्धिः आदेशः भवति। कदा, इति णिति च परे। इदानीं सखी औ इति यदा अस्ति तर्हि औ इति णिद्वद् अस्ति, णित् सदृशः अस्ति। अतः अयमपि णित् अस्ति इति बुध्यते।
पुनः णिति परे अजन्तस्य अङ्गस्य वृद्धिः। अजन्तस्य अङ्गस्य अन्त्यः अलः वृद्धिः भवति। अन्त्यस्य अलः वृद्धिः भवति कदा यति णिति च परे। अतः अत्र णित् प्रत्ययः परे अस्ति खलु? आम्। णित् प्रत्ययः परे अस्ति। सखी शब्दः अस्ति, णित् प्रत्ययः परे अस्ति। अतः सखी इत्यत्र अन्त्यः अलः कः अस्ति? सखी। सख अस्ति, पुनः ई अस्ति खलु, अतः सखी इति मेलित्वा जातम् अस्ति। पुनः औ अस्ति, णिद्वद् अस्ति, णित् सदृशः अस्ति। यद्यपि इयत् इत्यस्य उदाहरणम् अत्र न दृश्यते, णित् इत्यस्य उदाहरणम् अस्ति। णित् सदृशः प्रत्ययः औ प्रत्ययः। पुनः अजन्तम् अङ्गं किम् अस्ति? सखी शब्दः। अच् प्रत्याहारस्थः वर्णः अन्ते अस्ति, अतः अजन्तम् अङ्गं सखी शब्दः। पुनः अजन्तस्य अङ्गस्य अन्त्यस्य अलः स्थाने कः आदेशः भवति? णित् प्रत्यये परे कः आदेशः भवति? ऐ। वृद्धिरादेशः। वृद्धिरादेशः। केन सूत्रेण एतदुच्यते? अचो इति। णिति परे अजन्तस्य अङ्गस्य अन्त्यस्य अलः स्थाने वृद्धिरादेशः भवति। इदानीम् इकारस्य स्थाने वृद्धिः क्रियते चेत् कः आदेशः? ऐकारः। अस्तु, ऐकारः ऐ भवति, यतोहि आ ऐ औ एतेषां वृद्धिसंज्ञा अस्ति। पुनः सख ऐ, पुनः औ अस्ति, ऐ अनन्तरम् औ अस्ति। अत्र किं सन्धिकार्यं प्राप्तम्? तर्हि ऐकारस्य स्थाने कः आदेशः भवति? अय आदेशः। आय आदेशः भवति। सख, पुनः ऐकारस्य स्थाने आयादेशः पुनः औ अस्ति। मेलयामः चेत् किं भवति? सखायौ भवति खलु? सखायौ। अतः प्रथमा द्विवचने सखायौ इति रूपं निष्पद्यते। प्रथमा एकवचने सखा, पुनः द्विवचने सखायौ इति रूपं निष्पद्यते। पुनः अग्रे एवमेव यदा जस् प्रत्ययः परे भवति, अत्र अनङ्गादेशस्य प्रसङ्गः न भवति क्वापि, यतोहि सौ परे एव क्रियते, असम्बुद्धौ सौ। पुनः महोदय अत्र ऋतवत् भवति, ऋत नास्ति, अपि तु ऋतवत् भवति। एतस्य कारणेन अत्र अचोड् इति सूत्रः प्रयुक्तः। पश्यन्तु, णिद्वद् विधानं, णिद्वद् कृतं खलु, तस्य किमपि फलं स्यात्। णिति परे यत् कार्यं तत् णिद्वद् परे अपि भवति। एतदर्थमेव णिद्वद् विधानं खलु, एतदर्थमेव कृतं खलु। णिद्वद् किमर्थम् उक्तम्? एतत् णित् सदृशं भवतु। यत् णिति परे यत् कार्यम् अस्ति तत् णित्वति परे अपि भवतु। णित् सदृशः यः अस्ति तस्मिन् परे अपि तत् कार्यं भवतु। एतदर्थमेव णिद्वत्तु विधानं खलु। अतिदेशः एतदर्थमेव कृतः। स्पष्टमस्ति महोदय? महोदय पुनः एकवारं महोदय वदन्तु। राशु भगिनी पूर्वं वदन्तु भवती। महोदय अत्र प्रथमयोः पूर्वसवर्णः दीर्घ अस्य प्राप्ति आसीत्, तदा नादीचि इति सूत्रेण तस्य बाधा अभवत्। तदा ई अस्ति अत्र, तदनन्तरं ओ अस्ति, अतः इको यणचि इत्यस्य प्रवृत्ति भवति वा महोदय? तं बाधयित्वा अचो यणति अस्य प्रवृत्तिः आगता। एतदर्थं यदि वयं साक्षात् यण् कुर्मः तर्हि किं रूपं भवति? अत्र सख्यौ भवति खलु, सख्यौ इति भवति खलु, साक्षात् यण् कुर्मः चेत्। एतच्च इष्टं नास्ति, शुद्धं रूपं नास्ति एतत्, यतोहि अस्माभिः प्रयोगवशात् प्रक्रिया निर्माणं कृतमस्ति व्याकरणशास्त्रे। पूर्वं प्रयोगः आसीत्, पुनः प्रक्रिया। प्रयोगस्य अयं प्रयोगः शुद्धः नास्ति सखी शब्दविषये।
अतः का प्रक्रिया अत्र अनुश्रीयते इति वदन्ति। अत्र वृद्धि कथमपि भवितुं नार्हति। वृद्धिशास्त्रविधायकं किमपि सूत्रम् अत्र नास्ति सखी औ इति स्थिते। अतः पूर्वम् औ इत्यस्य प्रत्ययस्य इत्युक्ते सर्वनामस्थानसंज्ञकाः ये प्रत्ययाः तत्र सर्वत्रापि एतत् कार्यं भविष्यति। अस्तु, यतो हि तेषां णिद्वद्विधानं कृतं, पुनः णिति परे वृद्धिकार्यस्य विधानम् अस्ति शास्त्रे। अतः सखायौ इति रूपं साधयितुम् इयं प्रक्रिया अनुश्रीयते। साक्षात् यण कार्यं कुर्मः चेत् शुद्धं रूपं नायाति। अस्तु, अतः यणः अपि बाधकः कः भवति अचोणिति इति, यतो हि अस्य णिद्वत्वात् देशः कृतः विद्यते। सखि शब्दानन्तरं विशिष्य कृतः खलु, अन्य शब्दानां विषये नोक्तम्। अतः सखि शब्द विषये विशिष्य यः अतिदेशः कृतः स अतिदेशः सर्वान् अपि बाधयिष्यति। यत्किमपि शास्त्रं प्राप्तं तत् सखि शब्द विषये न प्रवर्तिष्यते, यतो हि अस्य विषये काचित् विशिष्टा प्रक्रिया निर्दिष्टा विद्यते। णिद्वत्व विधानं केवलं सखि शब्दानन्तरमेव अस्ति खलु। सख्युरसम्बुद्धौ सखि शब्द। आं वदन्तु। अत्र णित् बलवान् अस्ति, वयम् उक्तम्। आं तथा कल्पना कर्तुं शक्या, किन्तु तथा अस्ति यत् सखि शब्द विषये एव णित्वत्व विधानम् अस्ति विशिष्य। अतः अन्यः यः अपि अजन्त शब्दः अस्ति तस्य विषये इको यणचि इत्यस्य स्थलं तु अस्त्येव, तस्य प्राप्तिः अन्येषु स्थलेषु अस्ति। अतः अस्य विषये विशिष्टा या प्रक्रिया सा इको यणचि इत्यस्य कृते स्थलं न दास्यति। स्पष्टमस्ति इदानीं? निष्पद्यते। इदानीं प्रथमा बहुवचने कः प्रत्ययः भवति, शीघ्रं शीघ्रं पश्यामः। इयमेव प्रक्रिया आगच्छति। जस् प्रत्ययः। सखी अस्ति, जस् अस्ति। इदानीं किं भवति, जस् इति सर्वनामस्थानसंज्ञकम् अस्ति खलु। आम्। पुनः सम्बुद्धि भिन्नमपि अस्ति। आम्। अतः अस्य णिद्वत्वं भविष्यति वा? भविष्यति। केन सूत्रेण? अचोणिति इति सूत्रेण। सख्युरसम्बुद्धौ इत्यनेन णिद्वद्व विधानं पुनः अचोणिति इति णित् मत्वा कार्यं करोति। पूर्वं णित् अस्ति इति विधानं केन क्रियते? सख्युरसम्बुद्धौ। एतत् यदा णित् भवति, णिद्वत्वात् देशः अत्र कृतः, तदानीं किं सूत्रम् आयास्यति? अचोणिति इति। तदानीं णिति परे सखि शब्दस्य किं कार्यं करिष्यते? वृद्धि आदेश। वृद्धि आदेशः। वृद्धि आदेशः च कस्य भविष्यति? ईकारस्य। कः वृद्धिः? ऐ। स ख पुनः ऐ आदेशः भवति। केन सूत्रेण जातम् एतत्? अचोणिति। पुनः जस् इत्यत्र किम् अवशिष्यते? अस् इति। जकारस्य इति संज्ञा अस्ति, अस् अस्ति। पुनः ऐकारस्य कः आदेशः इदानीं? एचो यवायावः इति सूत्रेण। एचो अयवायावः इति सूत्रेण आयादेशः। आयादेशः। पुनः वर्णसम्मेलनं कुर्मः। सखायस् इति भवति खलु। सखायस्। पुनः पदान्तसकारः अस्ति खलु इदानीं। ऋत्वं पुनः विसर्गः। सखायर् इति भवति, यतो हि रु इत्यत्रापि उकारस्य इति संज्ञा अस्ति। अतः सखायर् पुनः विसर्गादेशः। सखायः। एवं प्रकारेण प्रथमा बहुवचने सखायः इति रूपं निष्पद्यते। अस्तु, स्पष्टमस्ति। पुनः अग्रे पश्यामः। अम् विभक्ति यदा पूर्वं एतत् पश्यामः, संबोधनं पश्यामः। संबोधने किम् उक्तम् इत्युक्ते सम्बुद्धि भिन्ने परे यदा संबोधनस्य हे सखीषु इत्येवं भवति।
सखी अत्र हे शब्दः केवलं संबोधन बोधनाय दीयते। सखी अस्ति पुनः सु अस्ति। अत्र किं भविष्यति? अत्र एतस्य पश्यन्तु का संज्ञा अस्ति? संबोधनस्य एकवचने एकवचनं सम्बुद्धिः। संबुद्धि संज्ञा अस्ति। संबुद्धि संज्ञा अस्ति अस्य संबोधनस्य एकवचने। पुनः सर्वनाम स्थान संज्ञा अपि अस्ति यद्यपि सर्वनाम स्थान संज्ञा अपि अस्ति, संबुद्धि संज्ञा अपि अस्ति, किन्तु सख्युरसम्बुद्धौ इति सूत्रे किम् उक्तं? संबुद्धि भिन्नं सर्वनाम स्थान संज्ञकम् अपेक्षितम्, किन्तु अत्र संबुद्धि संज्ञकं सर्वनाम स्थान संज्ञकम् अस्ति। अतः अत्र सख्युरसम्बुद्धौ इत्यस्य प्रवृत्तिः भविष्यति वा? न भविष्यति। तर्हि अत्र यः सुप्रत्ययः स णिद्वत् अपि न भविष्यति। णित् अयं न भविष्यति। णित् न भविष्यति चेत् अचोणिति इति न प्रवर्तिष्यते। सम्यक्? तर्हि किं कार्यं भविष्यति? सखी अस्ति पुनः स अस्ति। सखी अस्ति पुनः स अस्ति। इदानीम् अस्माभिः हल लुप्यते वा? अत्र किम् अस्ति? हल लोपाय किं सूत्रम् उक्तं? हल नी आभ्यो हलन्तात् आवन्तात्। ह्रस्वस्य गुणः। बहु सुन्दरं गदाधरजी। एतत् हरिशब्द विषये अस्माभिः पठितं खलु? ह्रस्वस्य गुणः इति सूत्रं पठितं। ह्रस्वान्तस्य गुणः भवति कदा? कदा गुणः भवति? ऋष्वन्तात् अङ्गस्य गुणः भवति सम्बुद्धि परे। ह्रस्वस्य गुणः अस्ति, अनेन गुणकार्यं क्रियते। तर्हि अत्रापि अस्माभिः अलोन्त्यस्य इति परिभाषायाः सञ्चारः कृतः आसीत् खलु? ह्रस्वस्य ह्रस्वान्तं यद् अङ्गं तदन्तस्य गुणः भवति। तदन्तस्य अन्त्यस्य अलः इत्युक्ते अन्त्यस्य अलः गुणः क्रियते चेत् इकारस्य गुणः। तर्हि किं भवति? सखे। सखे भवति पुनः स अस्ति। किं भवति इदानीं? सकारस्य लोपः भवति। एङ् ऋष्वात् सम्बुधेः। एङ् ह्रस्वात् सम्बुद्धे। एङन्तं भवति पुनः इतः सकारस्य लोपः भवति। एङ् ह्रस्वात् सम्बुद्धेः। अनेन सकारस्य लोपः पुनः सखे। हे सखे इति रूपं संबोधने भवति। एतत् किञ्चित् अवधेयं सखी शब्द विषये। अन्यत्र सर्वत्र तु सर्वनामस्थान संज्ञके अयं भवति। एकवारं सखे स लुप्यते किं सूत्रेण? एक ह्रस्वात् सम्बुद्धेः। अस्तु। एङ् ह्रस्वात् सम्बुद्धे। अस्माभिः रामशब्द विषये पठितं खलु? एङन्तात् ह्रस्वान्तात् च अङ्गात् हल लुप्यते सम्बुद्धेश्चेत्। तर्हि सम्बुद्धेः हल अस्ति, पुनः एङन्तम् अपि अस्ति एतत्, अतः सम्बुद्धेः हल लोपः भवति इदानीम्। अतः हे सखे इति रूपं निष्पद्यते। अस्तु, स्पष्टमस्ति? पुनः संबोधनस्य द्विवचने यथा प्रथमा द्विवचनं साधितं तथैव तदपि सिद्धं भवति। तत्र सर्वनामस्थान संज्ञा अस्ति, संबुद्धि संज्ञा नास्ति, अतः णिद्वत्वं भवति सख्युरसम्बुद्धौ इत्यनेन। पुनः अचोणिति इत्यनेन वृद्धिकार्यं। हे सखे, हे सखायौ, हे सखायः इत्येवं प्रकारेण संबोधनस्य रूपाणि सिद्धानि भवन्ति। पुनः अं प्रत्यये परे पश्यन्तु। सर्वनामस्थान संज्ञकानां पश्यामः अद्य। पुनः श्वः द्रक्ष्यामः। सखी अस्ति, पुनः अम् अस्ति। अम् अस्ति। इदानीं सखी शब्दानन्तरं पुनः अङ्गसंज्ञकात् सखी शब्दात् परं किम् अस्ति? अम् अस्ति। एतस्य सर्वनामस्थान संज्ञा अपि अस्ति खलु? नामस्थान संज्ञा अस्ति, संबुद्धि संज्ञा नास्ति। संबुद्धि संज्ञा नास्ति चेत् अस्य णिद्वत्वं भविष्यति खलु? केन सूत्रेण भविष्यति? सख्युरसम्बुद्धौ इत्यनेन णिद्वत्वं। पुनः णित् प्रत्ययः परे अस्ति, अतः सखी इत्यस्य इकारस्य वृद्धिकार्यं केन सूत्रेण? अचोयेणति। तर्हि सखे, सखै इति भवति खलु? सखै। पुनः अम् अस्ति।
इदानीम् एचो अयवायावः इत्यनेन आयादेशः तर्हि सखायं भवति खलु मेलयामः चेत् आम् अस्तु सखायं पुनः औट् प्रत्यये परे प्रथमा एकवचने यथा आसीत् तद्वदेव भवति खलु यतोहि औट् इत्यत्र टकारस्य इति संज्ञा अस्ति आम् सम्यक् अस्ति खलु औट् अस्ति टकारस्य इति संज्ञा औ एव अवशिष्यते अयमपि णिद्वद् भवति खलु आम् केन सूत्रेण सख्युरसम्बुधौ सम्बुद्धौ इत्यनेन अयमपि णिद्वद् अस्ति अतः वृद्धिकार्यं क्रियते केन सूत्रेण अचोणिति अचोणिति इत्यनेन वृद्धिकार्यं सखौ पुनः आयादेशः सखायौ सखायौ अस्तु सम्यक् अस्ति तर्हि सर्वनामस्थानप्रत्ययेषु एवं प्रकारेण णिद्वत्वादिदेशः क्रियते पुनः णिति प्रत्यये परे वृद्धेः विधानत्वात् तत्रापि वृद्धिकार्यं भवति अस्तु पुनः शश प्रत्यये परे अतिरिक्तं कार्यं नास्ति अतः पश्यामः तदपि शश प्रत्यये परे पूर्वं यत् अस्माभिः अधीतम् अस्ति तस्यैव अत्र कार्यं भवति सखी शब्दः अस्ति पुनः शश अस्ति शस इत्यस्य अस् इति अवशिष्यते खलु अस् सखी अस् इदानीम् अस् शश इत्यस्य सर्वनामस्थानसंज्ञा एव नास्ति खलु सर्वनामस्थानं नास्ति एतत् सर्वनामस्थानम् एव नास्ति तर्हि सर्वनामस्थानप्रत्यये परे एव अस्य णित्वत्वम् इत्युक्ते सर्वनामस्थानप्रत्ययः यः भवति तस्यैव णित्वत्वं भवति अस्य णित्वत्वमपि न भवति पुनः एतत् णित् नास्ति वस्तुतः णित् नास्ति णित्वत्वादिदेशोऽपि न भवति अतः अस्य इति प्रत्यये परे इदानीं किं भविष्यति सखी अस्ति अस् अस्ति सामान्यतया अत्र अतिरिक्तं सूत्रं न प्रवृत्तं किं सूत्रं प्रवर्तिष्यते प्रथमयोः पूर्वसवर्णः विभक्तेः अच अस्ति एतत् अतः प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्ण दीर्घादेशः यतोहि अकः प्रथमद्वितीययोः अचि परे इत्येवम् उच्यते अतः पूर्वसवर्ण दीर्घादेशः क्रियते चेत् सखी द्वयोः स्थाने दीर्घः आदेशः क्रियते खलु अकारस्य इकारस्य च स्थाने सखी अस्ति पुनः सखीस् इति भवति अयं सकारः अत्र आगच्छति सखीस् इदानीं पूर्वसवर्ण दीर्घानन्तरं शसः यः सकारः तस्य पुल्लिङ्गे कश्चन आदेशः विहितः कः आदेशः भवति नकार तस्मात् छचो न पुंसि इत्युक्ते पूर्वसवर्ण दीर्घानन्तरं यः शशः सकारः अस्ति तस्य नकारादेशः क्रियते पुल्लिङ्गे अतः किं रूपं निष्पद्यते सखीन् इति रूपं निष्पद्यते द्वितीया बहुवचने अस्तु पुनः तादिषु किमपि विशेषं कार्यं न भवति ता प्रत्यये परे किं भवति अत्र इनादेशः भविष्यति वा न भविष्यति ता इत्यस्य आ अस्ति सखी ता अस्ति पुनः ता अस्ति ता इत्यत्र आ अवशिष्यते इदानीं सन्धिकार्यं भवति सामान्येन किं सन्धिकार्यं भवति यणादेशः तर्हि इकारस्य यकारादेशः वर्णसम्मेलनं कुर्मः चेत् सख्या पुनः भ्यां प्रत्ययः अस्ति सखिभ्यां साक्षादेव भवति किमपि कार्यं नास्ति यतोहि सुपि च इत्यादीनां प्रवृत्तिः अत्र न भवति अतोऽङ्गस्य दीर्घः अतोऽङ्गस्य इकारः इत्येवम् उच्यते खलु अदन्ताङ्गविषये अस्ति तत् अतः तस्य प्रवृत्तिः नास्ति अत्र सखी अस्ति पुनः भ्याम् अस्ति अत्र वर्णसम्मेलनमेव भवति सखिभ्यां तद्वदेव भ्यस् प्रत्ययः इति यदा भवति तर्हि सखिभ्यः स्पष्टमस्ति एतत् खलु
आम् महोदय। आम्। आम्। पुनः सखिभ्यस् ऋत्वविसर्गं सखिभ्यः, सम्यक् खलु? सखिभ्यः। इदानीं सखी पुनः ङसि प्रत्यये परे विशिष्टं भविष्यति। ताभ्यां भिस् पुनः ङे अस्ति खलु? ङे प्रत्यये परे चतुर्थी एकवचने का प्रत्ययः भवति? महोदय अधिकं मा करोतु। एतत् केवलं पश्यामः, अत्र विरमामः, यतोहि ङसि ङस् प्रत्यये परे पुनः अतिरिक्तं कार्यं भविष्यति। अस्तु, अत्र अतिरिक्तं कार्यं नास्ति, केवलं प्रक्रियादर्शनं क्रियते अस्माभिः। अस्तु, कुर्मः गायत्री जी, एकमेव प्रयोगं कुर्मः, पुनः अन्ये त्यजामः। ङे अस्ति, ङे इत्यत्र एकारः अस्ति खलु? किं कार्यं भविष्यति इदानीं? सखी ङे। ए अस्ति, एकारः अस्ति, इको यणचि। इत्यनेन वर्णसम्मेलनं कुर्मः सख्ये। अस्तु, सम्यक् अस्ति। पुनः सखिभ्यां सखिभ्यः इति तु अस्ति एव। पुनः ङसि प्रत्यये परे अतिरिक्तं कार्यं भविष्यति, तत् वयं श्वः द्रक्ष्यामः। अस्तु, आम् महोदय। सम्यक् अस्ति। आम् महोदय, समासविषये भवती न्यायः किमपि कथितवती, तर्हि पुनः कथयति वा? पुनः सः एकवारं। न्यायः अस्ति द्वन्द्वविषये। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्पद्यते इति न्यायः अस्ति। महोदय लिखति वा? आम्, तदेव लिखामि एव, लेखनाय एव मार्जनं करोमि। आम् आम्। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदम् सकारः अस्ति। अस्तु, श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते। प्रत्येकम् अभिसम्बध्यते इति अस्ति। सम्बध्यते। अस्तु, अयम् अस्ति न्यायः। इत्युक्ते द्वन्द्वादौ द्वन्द्वसमासः यः अस्ति, तस्य यद्यपि एतस्य इदानीं विश्लेषणं कुर्मः चेत् द्वन्द्वस्य आदिपदस्य समीपे यः अस्ति, एवं कश्चन अर्थः आगच्छति। अन्त्यपदम् अन्त्यसमीपवाचकम्, आदिपदम् आदिसमीपवाचकं, पुनः द्वन्द्वमध्ये मध्यपदं तु मध्यवाचकम् अस्ति एव। अस्तु, इत्येवं प्रकारेण द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदम्। इदानीं ञणौ इत्येवं प्रकारेण द्वन्द्वः कृतः खलु? द्वन्द्वसमासः अस्ति। अन्ते श्रूयमाणं पदं किम् अस्ति? इत् पदम् अस्ति। अस्ति खलु? अन्ते श्रूयमाणं पदम् इत् पदम्। अतः द्वन्द्वान्ते श्रूयमाणं पदम्, अयम् अंशः अत्र प्रवर्तते। एतत् सम्पूर्णः न्यायः अयम् अस्ति, किन्तु अत्र द्वन्द्वान्ते इत्यंशः यः अस्ति सः प्रवर्तते। द्वन्द्वसमासस्य अन्ते अन्त्यपदस्य समीपं यत् पदं श्रूयमाणम् अस्ति, तस्य प्रत्येकम् अन्वयः भवति। यकारेण सह अपि अन्वयः, नकारेण सह अपि अन्वयः। अस्तु, इत्येवं प्रकारेण अयं न्यायः अस्ति। तथैव द्वन्द्वादौ आदौ किमपि पदमस्ति चेत् तस्यापि प्रत्येकम् अभिसम्बन्धः, मध्ये किञ्चन पदमस्ति चेदपि प्रत्येकम् अभिसम्बन्धः। अस्तु, सम्यक् अस्ति। अन्यः कश्चन प्रश्नः? अन्यः कश्चन प्रश्नः? आं, वदन्तु। सखी शब्दस्य का संज्ञा? किमिति? सखी शब्दस्य का प्रातिपदिक संज्ञा? सखी संज्ञा। अस्तु महोदय। तदेव, तदर्थम् एव पश्यन्तु, अस्माभिः घी संज्ञा विषये प्रक्रिया दृष्टा खलु। पुनः तत्र किं लिखितम् आसीत्? शेषो घी असखी। सखी वर्जस्यैव सा संज्ञा अस्ति।
अतः सखी शब्दे का प्रक्रिया भवति इति इदानीं दर्शयन्ति। यतोहि तत्र घी-संज्ञा नास्ति, घी-संज्ञकेषु या प्रक्रिया अनुस्रियते तस्य अनुसरणं तत्र भवितुं नार्हति। अतः सखी शब्द विषये या विशिष्टा प्रक्रिया तस्यैव इदानीम् अस्माभिः दर्शनं क्रियते। अस्तु।